ललिता सहस्रनाम स्तोत्रम् ध्यानम् अरुणाम् करुणाम् तरंगिताक्षी धृतपाशाम् कुश पुष्पबाण चापाम् अणिमादिभिरावृताम् मयूखैः अहमित्येव विभावये भवानी ध्याये पद्मासनस्ताम् विकसितवदनाम् पद्मपत्रायताक्षी हेमाभाम् पीतवस्त्राम् करकलितलसद्देम पद्माम्बराङ्गी सर्वालङ्कारयुक्ताम् सततमभयदाम् भक्तनम्राम् भवानी श्रीविद्याम् शान्तमूर्तिम् सकलसुरनुताम् सर्वसम्पत्प्रदात्री ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाशाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलशत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्रलक्ष्मीपरीवाहचलन्मीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्तितिरस्कारिनासाभरणभासुरा कदम्बमञ्जरीक्लुप्तकन्नपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मराजशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्वला कर्पूरवीटिकामोदसमाकर्षद्दिगन्तरा निजसल्लापमाधुर्य विनिर्वर्तितकच्छपि मन्दस्मितप्रभापूरमज्जत्कामे समानसा अनाकलितसादृश्य शुभकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ता फलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमाणि लता फलकुचद्वयी लक्ष्यरोमलताधारता समुन्नेय मध्यमा स्तनभारदणन्मध्यपट्टबन्धवळित्रया अरुणारुणकौसुम्भवस्त्रभास्वत्कटीचटी रत्नकिङ्किणिकारम्यरसनादामभूषिता कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्विता माणिक्यमकुटाकारजानुद्वयविराजिता इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्घिका गूढगुल्फा कूर्मपृष्टजयिष्णुप्रपदान्विता नखरीधिरिसञ्छन्नसमज्जनतमोगुणा पदद्वयप्रभाजालपराकृतसरोरुहा सिञ्जानमणिमञ्जीरमण्डितस्त्रीपदाम्बुजा मराणीमन्दगमना महालावण्यसेवदिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घातस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्तशक्तिसेनासमन्विता सम्पत्करी समारूढसिन्दुरव्रजसेविता अश्वारूढादिस्थिताशकोटिकोटिभिरावृता चक्रराजरधारूढ सर्वायुध परिष्कृता
गेयचक्ररधारूढ मन्त्रिणी परिसेविता गिरिचक्ररधारूढ दण्डनाथा पुरस्कृता ज्वालामालिनी काशीप्तवह्नि प्राकार मध्यगा भण्डसैन्यवधोद्युक्त शक्ति विक्रमहर्षिता नित्या पराक्रमाटोप निरीक्षण समुत्सुका भण्डपुत्र वधोद्युक्त बाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचित विषङ्गवदतोषिता त्रिशुक्र प्राणहरण वाराही वीर्यनन्दिता कामेश्वर मुखालोक कल्पित श्री गणेश्वरा महागणेश निर्भिन्न विघ्नयन्त्र प्रहर्षिता भण्डा सुरेन्द्र निर्मुक्त शस्त्र प्रत्यक्षवर्षिणी कराङ्गुलिनखोत्पन्न नारायण दशाकृतिः महापाशुपताश्राणि निर्दग्धासुरसैनिका कामेश्वरास्त्र निर्दग्ध सभण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभवा हर नेत्राग्नि सन्दग्ध काम सञ्जीवनौषधिः श्रीमद्वाघव कूटैक स्वरूप मुख पङ्कजा कण्ठाधकटि पर्यन्त मध्यकूट स्वरूपिणी शक्तिकूटैक तापन्न कट्य धोभागधारिणी मूल मन्त्रात्मिका मूल कूटत्रय कलेबरा कुलामृतैक रसिका कुल संकेत पालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचार तत्परा मूलाधारैक निलया ब्रह्म ग्रन्थि विभेदिनी मणिपूरान्तरुदिता विष्णु ग्रन्थि विभेदिनी आज्ञाचक्रान्तराणस्था रुद्र ग्रन्थि विभेदिनी सहस्राराम्बुजारूढा सुधा साराभिवर्षिणी कटिल्लता कमरुचि षट्चक्रोपरि संस्थिता महाशक्ति कुण्डलिनी विसतन्तुतनीयसी भवानी भावनागम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तप्रिया भक्तिगम्या भक्तिवश्याभयापहा शाम्भवी शारदाराध्या सर्वाणी सर्वदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा निष्कारणा विष्कलङ्का निरुपाधिर्निरीश्वरा नीरागारागमधिनी निर्मदा मदनाशिनी निश्चिन्ता विरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममता हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निःसंशया संशयघ्नी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमधनी निष्क्रया निष्परिग्रहा निस्तुला नीलचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा दुष्टदूरा दुराचार शमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मणी माहेश्वरी महादेवी महालक्ष्मी गृढप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारथिः महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगीश्वरेश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महाताण्डव साक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी
महाचतुष्टि कोटि योगिनी गण सेविता मनु विद्या चंद्र मंडल मध्यगा चारु रूपा चारु हासा चारु चंद्र कलाधरा चराचर जगन्नाथा चक्र राज निकेतना पार्वती पद्मनयना पद्मराग समप्रभा पंच प्रेतासनासीना पंच ब्रह्मस्वरूपिणी चिन्मयी परमानंदा विज्ञान घन रूपिणी ध्यान ध्यातृध्येय रूपा धर्मा धर्म विवर्जिता विश्वरूपा जागरिणी स्वपंती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविंद रूपिणी संहारिणी रुद्र रूपा तिरोधानकरीश्वरी सदा शिवानुग्रहता पंचकृत्य परायणा भानुमंडल मध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावली सहस्रशीर्ष वदना सहस्राक्षी सहस्रपात आब्रह्मकीट जननी वर्णाश्रम विधायिनी निजाज्ञा रूप निगमा पुण्या पुण्य फल प्रदा श्रुति सीमंत सिंदूरी कृत पादाब्ज धूलिका सकलागम संदोह सुक्ति संपुट मौक्तिका पुरुषार्थ प्रदा पूर्णा भोगिनी भुवनेश्वरी अंबिका नादि निधना हरि ब्रह्मेन्द्र सेविता नारायणी नाद रूपा नाम रूप विवर्जिता ह्रीकारी श्रीमती सृज्या हेयोपादेय वर्जिता राजराजार्चिता राज्ञी रम्या राजीवलोचना रंजनी रमणी रस्या रणसिंकिणी मेखला रमा राकेन्दु वदना रति रूपा रति प्रिया रक्षाकरी राक्षसग्नी रामा रमण लंपटा काम्या कामकला रूपा कदंब कुसुम प्रिया कल्याणी जगती कंदा करुणा रस सागरा कलावती कलालापा कांता कादंबरी प्रिया वरदा वामनयना वारुणी मद विह्वला विश्वाधिका वेद वेद्या विंध्याचल निवासिनी विधात्री वेद जननी विष्णु माया विलासिनी क्षेत्र स्वरूपा क्षेत्रेसी क्षेत्र क्षेत्रज्ञ पालिनी क्षय वृद्धि विनुर्मुक्ता क्षेत्रपाल समर्चिता विजया विमला वंद्या वंदारुजन वत्सला वाग्वादिनी वामकेशी वह्निमंडल वासिनी भक्ति मत्कल्पलतिका पशुपाश विमोचिनी संहृता शेष पाषंडा सदाचार प्रवर्तिका तापत्रयाग्नि संतप्त समाह्लादन चंद्रिका तरुणी तापसाराध्या तनु मध्या तमोपहा क्षितिस्तत्पदलक्ष्यार्था चिदेकर स्वरूपिणी स्वात्मानंद लवीभूत ब्रह्माद्यानंद संततिः परा प्रत्यक्षिती रूपा पश्यन्ती परदेवता मध्यमा वैखरी रूपा भक्तमानस हंसिका कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृंगार रस संपूर्णा जया जालंधर स्थिता मोड्यान पीठ निलया बिंदु मंडल वासिनी रहो याग क्रमाराध्या रहस्तर्पण तर्पिता सद्य प्रसादिनी विश्व साक्षिणी साक्षिवर्जिता षडंग देवता युक्ता षाड्गुण्य परिपूरिता नित्य क्लिन्ना निरुपमा निर्वाण सुखदायिनी नित्या षोडशिका रूपा श्रीकंठार्थ शरीरिणी प्रभावती प्रभा रूपा प्रसिद्धा परमेश्वरी मूल प्रकृतिरव्यक्ता व्यक्ता व्यक्त स्वरूपिणी व्यापिनी विविधाकारा विद्या विद्या स्वरूपिणी महाकामेश नयन कुमुदाह्लाद कौमुदी भक्तहार्दतमो भेद भानु मध्वानु संततिः शिवदूती शिवाराध्या शिवमूर्ति शिवंकरी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा चिच्छक्तिश्चेतना रूपा जडशक्तिर्जडात्मिका गायत्री व्याकृति संध्या द्विजबृन्द विसेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता
నిస్సీమ మహిమా నిత్య యౌవన మద సారిణి మద ఘూర్ణిత రక్తాక్షి మద పాటల గండవు చందన ద్రవ దిగ్ధాంగి చాంపేయ కుసుమ ప్రియా కుశలా కోమలాకారా కురుకుళ్ళా కులేశ్వరి కులకుండాలయా కౌల మార్గ తత్పర సేవిత కుమార గణనాథాంబా తుష్టి పుష్టిర్మతి భృతి శాంతి స్వస్తిమతి కాంతి నందిని విఘ్ననాశిని తేజోవతి త్రినయన లోలాక్షి కామరూపిణి మాలిని హంసిని మాత మలయాచలవాసిని సుముఖి నళిని శుభ్రు శోభనా సురనాయిక కాళకంఠి కాంతిమతి శోభిని సూక్ష్మరూపిణి వజ్రేశ్వరి వామదేవి వయోవస్థా వివర్జిత సిద్ధేశ్వరి సిద్ధ విద్యా సిద్ధ మాతా యశస్విని విశుద్ధ చక్ర నిలయా రక్త వర్ణా త్రిలోచన ఖట్వాంగాది ప్రహరణ వదనైక సమన్విత పాయసాన ప్రియా తక్షా పశులోక భయంకరీ అమృతాది మహాశక్తి సమృతా డాకినీశ్వరీ అనాహతాబ్జ నిలయా శ్యామా భావదనద్వయా దంష్ట్రోజ్వలా క్షమాలాది ధరా రుధిర సంస్థిత కాళరాజ్యాది శక్యోఘ వృతా సిజ్ఞోధన ప్రియా మహావీరేంద్ర వరదా రాకిణ్యంబా స్వరూపిణి మణిపూరాబ్జ నిలయా వదనత్రయ సంయుత వజ్రాధికాయుధోపేత డామర్యాదిభిరావృత రక్తవర్ణా మాంస నిష్టా గుడాన్న ప్రీత మానస సమస్త భక్త సుఖదా లాకిణ్యంబా స్వరూపిణి స్వాదిష్టానాంబు జగత చతుర్వక్త్ర మనోహర శూలాధ్యాయుధ సంపన్నా పీత వర్ణాతి గర్విత మేధో నిష్టా మధు ప్రీత బందిన్యాది సమన్విత దధ్యన్నాసక్త హృదయా కాకిని రూపధారిణి మూలాధారాంబుజారూఢా పంచవక్రాస్తి సంస్థిత అంకుశాది ప్రహరణ వరదాది విశేషిత ముద్గోధనాసక్త చిత్త సాకిన్యంబా స్వరూపిణి ఆజ్ఞాచక్రాబ్జ నిలయా శుక్లవర్ణా షడానన మజ్జా సంస్థా హంసవతి ముఖ్య శక్తి సమన్విత హరిద్రానైక రసికా హాకిని రూపధారిణి సహస్రదళ పద్మస్థా సర్వవర్ణోపశోభిత సర్వాయుధర శుక్ల సంస్థిత సర్వతోముఖి సర్వోదన ప్రీత చిత్త యాకిన్యంబా స్వరూపిణి స్వాహా స్వధామతిర్మేధ స్మృతి శ్రుతిరనుత్తమ పుణ్యకీర్తి పుణ్యలభ్య పుణ్యశ్రవణ కీర్తన పులోమజార్చిత బంధమోచనీ బంధురాలక విమర్శరూపిణీ విద్యా వియదాది జగత్ప్రసూ సర్వవ్యాధి ప్రశమని సర్వమృత్యు నివారిణి అగ్రగణ్యా చింత్య రూపా కలి కల్మషనాశిని కాత్యాయని కాళహంత్రి కమలాక్షని సేవిత తాంబూల పూరిత ముఖి దాడిమీ కుసుమ ప్రభా మృగాక్షి మోహిని ముఖ్యా మృడాని మిత్ర రూపిణి నిత్య తృప్తా భక్త నిధిర్నియంత్రి నిఖిలేశ్వరి మైత్ర్యాదివాసనారభ్య మహాప్రళయ సాక్షిణి పరాశక్తి పరానిష్ట ప్రజ్ఞాన ఘన రూపిణి మాద్వీపానాల సామర్థ మాతృకా వర్ణ రూపిణి మహాకైలాస నిలయా మృణాళ మృదు దోర్లత మహనీయాదయా మూర్తి మహాసామ్రాజ్యశాలిని ఆత్మవిద్యా మహావిద్యా శ్రీ విద్యా కామసేవిత శ్రీ షోడసాక్షరీ విద్యా త్రికూట కామకోటిక కటాక్ష కింకరీ భూత కమలా కోటి సేవిత శిరస్థిత చంద్ర నిభా పాలసేంద్రదను ప్రభా హృదయస్కార విప్రఖ్యా త్రికోణాంతర దీపిక దాక్షాయణీ దైత్యహంత్రి దక్ష యజ్ఞ వినాశిని దరాందోళిత దీర్ఘాక్షి దరహాసో జలన్ముఖి గురుమూర్తి గుణనిధి గోమాతా గుహ జన్మభూ దేవేశీ దండ నీతిస్థా దహరాకాశ రూపిణి ప్రతిపన్ముఖ్య రాకాంత తిథి మండల పూజిత కళాత్మికా కళానాథ కావ్యాలాప వినోదిని సచామర రమావాణి సవ్య దక్షిణ సేవిత
आदिशक्तिरमेयात्मा परमा पावना कृतिः अनेक कोटि ब्रह्मांड जननी दिव्य विग्रह ईंकारी केवला गुह्या कैवल्य पददायिनी त्रिपुरा त्रिजगद्वंद्या त्रिमूर्ति त्रिदशेश्वरी त्रक्षरी दिव्य गंधाढ्या सिंदूर तिलकांचिता उमा शैलेन्द्र तनया गौरी गंधर्व सेविता विश्वगर्भा स्वर्ण गर्भा वरदा वागधीश्वरी ध्यान गम्या परिच्छेद्या ज्ञानदा ज्ञान विग्रह सर्व वेदांत संवेद्या सत्यानंद स्वरूपिणी लोपा मुद्रार्चिता लीला क्लप्त ब्रह्मांड मंडला अदृश्यादृश्य रहिता विज्ञात्री वेद्य वर्जिता योगिनी योगदा योग्या योगानंदा युगंधरा इच्छा शक्ति ज्ञान शक्ति क्रिया शक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्ति रजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैकस्मरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानंदा बलिप्रिया भाषा रूपा बृहस्तेना भावा भाव विवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजकृपा राजपीठ निवेशित निजाश्रिता राज्यलक्ष्मी कोशनाथा चतुरंग बलेश्वरी साम्राज्यदायिनी सत्य संध्या सागर मेखला दीक्षिता दैत्य शमनी सर्वलोकवशंकरी सर्वार्धदात्री सावित्री सच्चिदानंद रूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहांबा गुह्य रूपिणी सर्वोपाधि विदुर्मुक्ता सदा शिव पतिव्रता संप्रदायेश्वरी साध्वी गुरुमंडल रूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणांबा गुह्य काराध्या कोमलांगी गुरुप्रिया स्वतंत्रा सर्वतंत्रेसी दक्षिणा मूर्ति रूपिणी सनकादि समाराध्या शिव ज्ञान प्रदायिनी चित्कलानंद कलिता प्रेम रूपा प्रियंकरी नाम पारायण प्रीता नंदी विद्यानटेश्वरी मिथ्या जगदधिष्ठाना मुक्तिदा मुक्ति रूपिणी लास्य प्रिया नयकरी लज्जा रंभादि वंदिता भवदा वसुधा वृष्टि पापारण्य दवानला दौर्भाग्य तूलवा तूला जरा ध्वांतर विप्रभा भाग्याब्धि चंद्रिका भक्त चित्त केकी घना घना रोग पर्वत दंबोली मृत्यु दारु कुठारिका महेश्वरी महाकाली महाग्रासा महासना अपर्णा चंडिका चंड मुंडा सुर निषूदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गधात्री सुभगा त्रयंबका त्रिगुणात्मिका स्वर्गा पवर्गदा शुद्धा जपा पुष्प निभाकृतिः ओजोवती युगिधरा यज्ञ रूपा प्रियव्रता दुराराध्या दुराधर्षा पाटली कुसुम प्रिया महती मेरु निलया मंदार कुसुम प्रिया वीराराध्या विराट रूपा विरजा विश्वतो मुखी प्रत्यग रूपा पराकाशा प्राणदा प्राण रूपिणी मार्तांड भैरवाराध्या मंत्रिणी नस्त राज्यदू त्रिपुरेशी जयत्सेना निस्त्रै गुण्या परा परा सत्य ज्ञानानंद रूपा सामरस्य परायणा कपर्दिनी कलामाला कामधुक् कामरूपिणी कलानिधि काव्यकला रसज्ञा रससेवदिः
पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परं ज्योतिः परं धाम परमाणुः परात्परा पाशहस्ता पाशहंत्री परमंत्र विभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणी ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशत्पीतरूपिणी विशृङ्खला विविक्तस्ता वीरमाता वियत्प्रसूः मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगज्ञी भवचक्रप्रवर्तिनी छन्दःसारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी जन्म मृत्यु जरा तप्त जन विश्रान्तिदायिनी सर्वोपनिषदुद्दुष्टा शान्त्यतीत कलात्मिका गम्भीरा गगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा कार्यकारण निर्मुक्ता कामकेलितरङ्गिता कनत्कनकताटङ्का लीला विग्रहधारिणी अजाक्षय विनुर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा त्रयी त्रिवर्ग निलया त्रिस्रा त्रिपुरमालिनी नियामया निरालम्बा सात्मा रामा सुधा श्रुतिः संसार पङ्क निर्मग्न समुद्धरण पण्डिता यज्ञप्रिया यज्ञकर्त्री यजमान स्वरूपिणी धर्माधारा धनाध्यक्षा धनधान्य विवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनि निलया कूटस्था कुलरूपिणी वीरगोष्ठी प्रिया वीरा नैष्कर्म्यानादरूपिणी विज्ञानकरणा कल्या विदग्धा वैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी सव्यापसव्यमार्गस्था सर्वा पद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता चैतन्याढ्य समाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा तरुणादित्यपाटला दक्षिणा दक्षिणाराध्या धरस्मेरमुखाम्बुजा कौलिनी केवला नर्घ्य कैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्कृतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी धराधरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता समात्मिका बन्धुककुसुमप्रख्या बाला लीला विनोदिनी सुमङ्गली सुखकरी सुवेशाढ्या सुवासिनी सुवासिन्यच्चन प्रीता शोभना शुद्धमानसा बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा अनगाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासातिशयज्ञाता षड्भातीतरूपिणी अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका आबालवोपविदिता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका
एवं श्रीललिता देव्या नाम्नाम् साहस्रकम् जगुः। इति श्री ब्रह्मांड पुराणे उत्तरखंडे श्री हयग्रीव अगस्त्य संवादे श्री ललिता रहस्य नाम साहस्र स्तोत्र कथनं नाम द्वितीयोऽध्यायः समाप्तः। अथ श्री ललिता सहस्र नाम स्तोत्र फलस्तुतिः। इत्येतन्नाम साहस्रम् कथितं ते घटोद्भव रहस्यानां रहस्यं च ललिता प्रीतिदायकम् सर्वापमृत्युशमनम् कालमृत्युनिवारणम् सर्वज्वरार्तिशमनम् दीर्घायुष्यप्रदायकम् अनेन सदृशं स्तोत्रम् न भूतं न भविष्यति सर्वरोगप्रशमनम् सर्वसम्पत्प्रवर्धनम् पुत्रप्रदमपुत्राणाम् पुरुषार्थप्रदायकम् इदं विशेषात् श्रीदेव्याः स्तोत्रम् प्रीतिविधायकम् जपे नित्यं प्रयत्नेन ललितोपास्ति तत्परः प्रातः स्नात्वा विधानेन सन्ध्या कर्म समाप्य च पूजा गृहं ततो गत्वा चक्रराजं समर्चयेत् विद्यां जपे सहस्रं वा त्रिशतं शतमेव वा रहस्य नाम साहस्रम् इदं पश्चा पठे नरः जन्म मध्ये सकृच्चापि यये तत्पठते सुधीः तस्य पुण्यफलं भक्ष्ये शृणुत्वं कुम्भसम्भव गङ्गादि सर्वतीर्थेषु यस्नायात् कोटिजन्मसु कोटिलिङ्गप्रतिष्ठां च यः कुर्यादविमुक्तके कुरुक्षेत्रे तु यो दद्यात् कोटिवारं रविग्रहे कोटिसुवर्णभाराणां श्रोत्रियेषु द्विजन्मसु यः कोटिं हयमेधानाम् आहरेत् गाङ्गरोधसी आचरेत् कूपकोटिर्यो निर्जले मरुभूतले दुर्भिक्षेय प्रतिदिनं कोटिब्राह्मणभोजनम् श्रद्धया परया कुर्यात् सहस्रं परिवत्सरान् तत्पुण्यं कोटिगुणितं भवेत् पुण्यमनुत्तमम् रहस्य नाम साहस्रे नाम्नोऽप्येकस्य कीर्तनात् रहस्य नाम साहस्रे नामैकमपि यः पठेत् तस्य पापानि नश्यन्ति महान्त्यपि न संशयः नित्यकर्मानुष्ठानात् निषिद्धकरणादपि यत्पापं जायते पुंसाम् तत्सर्वं नश्यति ध्रुवम् बहुनात्र किमुक्तेन शृणुत्वं कुम्भसम्भव अत्रैव नाम्नो या शक्तिः पातकानां निवर्तने तन्निवर्त्यमघं कर्तुम् नालं लोकाश्चतुर्दश यस्त्यक्त्वा नाम साहस्रम् पापहानिमभीप्सति स हि शीतनिवृत्त्यर्थम् हिमशैलं निषेवते भक्तो यः कीर्तये नित्यम् इदं नाम सहस्रकम् तस्मै श्रीललिता देवी प्रीताभीष्टं प्रयच्छति अकीर्तयन्निदं स्तोत्रम् कथं भक्तो भविष्यति नित्यं सङ्कीर्तनाशक्तः कीर्तयेत् पुण्यवासरे सङ्क्रान्तौ विषुवे चैव स्वजन्मकृतये यने नवम्या वा चतुर्दश्याम् सितायाम् शुक्रवासरे कीर्तयेन्नाम साहस्रम् पौर्णमास्याम् विशेषतः पौर्णमास्याम् चन्द्रबिम्बे ज्ञात्वा श्रीललिताम्बिकाम् पञ्चोपचारैः सम्पूज्य पठेन्नाम सहस्रकम् सर्वे रोगाः प्रणश्यन्ति दीर्घायुष्यम् च विन्दति अयम् आयुष्करो नाम प्रयोगः कल्पचोदितः ज्वरातिं शिरसि सृष्ट्वा पठेन्नाम सहस्रकम् तक्षणात् प्रशमम् याति शिरस्तोदो ज्वरोऽपि च सर्वव्याधिनिवृत्त्यर्थम् पुष्पा भस्म जपेदिदम् तद्भस्मधारणादेव नश्यन्ति व्याधयक्षणात्
जलम संमन्त्र्य कुम्भस्थम् नाम साहस्रतो मुने अभिषिञ्चे ग्रहग्रस्तान् ग्रहा नश्यन्ति तत्क्षणात्। सुधा सागर मध्यस्थाम् ध्यात्वा श्रीललिताम्बिकाम् यः पठे नाम साहस्रम् विषम् तस्य विनश्यति। वन्ध्यानाम् पुत्र लाभाय नाम साहस्रमन्त्रितम् नवनीतम् प्रदद्यातु पुत्रलाभम् भवेद्ध्रुवम्। देव्याः पाशेन सम्बद्धाम् आकृष्णामङ्कुशेन च ध्यात्वा भीष्टाम् त्रियम् रात्रौ जपेन्नाम सहस्रकम्। आयाति स्वसमीपम् सा यद्यप्यन्तः पुरम् गता राजा कर्षण कामश्चेत् राजा वसदतिन्मुखः। त्रिरात्रम् यः पठेदेतत् श्रीदेवी ध्यान तत्परः स राजा पारवश्येन तुरङ्गम् नाम तङ्गजम्। आरुह्यायाति निकटम् दासवत्र निपत्य च तस्मै राज्यम् च कोशम् च ददात्येव वशम् गतः। रहस्य नाम साहस्रम् यः कीर्तयति नित्यशः तन्मुखालोकमात्रेण मुख्या लोकत्रयम् मुने। यस्विदम् नाम साहस्रम् सकृत् पठति भक्तिमान् तस्य ये शस्त्रवस्तेषाम् निहन्ति शरभेश्वरः। यो वाभिचारम् कुरुते नाम साहस्रपाठके निर्वर्त्य तत्क्रियाम् हन्यात् तम् वै प्रत्यङ्गिरा स्वयम्। ये क्रूरदृष्ट्या वीक्षन्ते नाम साहस्रपाठकम् तासन्धान् कुरुते क्षिप्रम् स्वयम् मार्ताण्डभैरवः। धनम् यो हरते चोरो नाम साहस्रजापिनः यत्र यत्र स्थितम् वापि क्षेत्रपालो निहन्ति तम्। विद्यासु कुरुते वादम् यो विद्वान् नाम जापिना तस्य वाक्स्तम्भनम् सद्यः करोति न कुलेश्वरी। यो राजा कुरुते वैरम् नाम साहस्रजापिना चतुरङ्गबलम् तस्य दण्डिनी संहरे स्वयम्। यः पठे नाम साहस्रम् षण्मासम् भक्ति संयुतः लक्ष्मीश्चाञ्चल्यरहिता सदा तिष्ठति तद्गृहे। मासमेकम् प्रतिदिनम् त्रिवारम् यः पठे नरः भारती तस्य जिह्वाग्ररङ्गे नृत्यति नित्यशः। यस्वेकवारम् पठति पक्षमात्रमतन्द्रितः मुह्यन्ति कामवशगा मृग्याक्षस्तस्य वीक्षणात्। यः पठे नाम साहस्रम् जन्म मध्ये स कृण्डरः तदृष्टिगोचराः सर्वे मुच्यन्ते सर्वकिल्बिषैः। यो वेति नाम साहस्रम् तस्मै देयम् द्विजन्मने अन्नम् वस्त्रम् धनम् धान्यम् नान्येभ्यस्तु कदाचन। श्रीमन्तराजम् यो वेत्ति श्रीचक्रम् यः समर्चति यः कीर्तयति नामानि तम् सत्पात्रम् विदुर्बुदाः तस्मै देयम् प्रयत्नेन श्रीदेवी प्रियमिच्छत। न कीर्तयति नामानि मन्त्रराजम् न वेत्ति यः पशुतुल्यस्य विज्ञेयः तस्मै दत्तम् निरर्थकम्। परीक्ष विद्या विदुषः तेभ्यो दद्याद्विचक्षणः। श्रीमन्तराज सदृशो यथा मन्त्रो न विद्यते देवता ललिता तुल्या यथा नास्ति घटोद्भव। रहस्य नाम साहस्रतुल्या नास्ति तथा स्तुतिः लिखित्वा पुस्तके यस्तु नाम साहस्रमुत्तमम्। समर्थये सदा भक्त्या तस्य तुष्यति सुन्दरी बहुनात्र किमुक्तेन शृणुत्वम् कुम्भ सम्भव। नानेन सदृशम् स्तोत्रम् सर्वतन्त्रेषु विद्यते तस्मादुपासको नित्यम् कीर्तयेदिदमादरात्। येभिर्नाम सहस्रैस्तु श्रीचक्रम् योर्चयेत् सकृत् पद्मैर्वा तुलसी पत्रैः कल्हारैर्वा कदम्बकैः चम्पकैर्जाति कुसुमैः मल्लिका करवीरकैः उत्पलैर्बिल्व पत्रैर्वा कुन्दकेसर पाटलैः अन्यैः सुगन्धि कुसुमैः केतकी माधवी मुखैः। तस्य पुण्यफलम् वक्तुम् न शक्नोति महेश्वरः सा वेत्ति ललिता देवी स्वचक्रार्चनजम् फलम्। अन्ये कथम् विजानीयुः ब्रह्माद्या स्वल्पमेधसः प्रतिमासम् पौर्णमास्या येभिर्नाम सहस्रकैः।
रात्रौ यश्चक्र राजस्था अर्चयेत् परदेवताम् स एव ललिता रूप सद्रूपा ललिता स्वयम् न तयोर्विद्यते भेदो भेदकृत् पापकृत् भवेत् महानवम्यायो भक्तः श्रीदेवी चक्रमध्यगाम् अर्चये नाम सहस्रैः तस्य मुक्तिः करे स्थिता यस्तु नाम सहस्रेण शुक्रवारे समर्चयेत् चक्रराजे महादेवी तस्य पुण्यफलम् शृणु सर्वान् कामान् अवाप्नोति सर्वसौभाग्य संयुतः पुत्र पौत्रादि संयुक्तो भुक्त्वा भोगान्यदेप्सितान् अन्ते श्रीललिता देव्याः सायुज्यमति दुर्लभम् प्रार्थनीयम् शिवाद्यैश्च प्राप्नोत्येव न संशयः यः सहस्रम् ब्राह्मणानाम् येभिर्नाम सहस्रकैः समर्थ्य भोजयेद्भक्त्या पायसापूपषड्रसैः तस्मै प्रीणाति ललिता स्वसाम्राज्यम् प्रयच्छति न तस्य दुर्लभम् वस्तु त्रिषु लोकेषु विद्यते निष्कामकीर्तयेद्यस्तु नाम साहस्रमुत्तमम् ब्रह्मज्ञानमवाप्नोति येन मुच्येत बन्धनात् धनाद्धि धनमाप्नोति यशोद्धि चाप्नुयाद्यशः विद्याद्धि चाप्नुयाद्विद्याम् नाम साहस्रकीर्तनात् नानेन सदृशम् स्तोत्रम् भोगमोक्षप्रदम् मुने कीर्तनीयमिदम् तस्मात् भोगमोक्षाद्भिर्नरैः चतुराश्रयनिष्ठैश्च कीर्तनीयमिदम् सदा स्वधर्मसमनुष्ठान वैकल्यपरिपूर्तये कलौ पापैकबहुले धर्मानुष्ठानवर्जिते नाम सङ्कीर्तनम् मुक्त्वा नृणान्नान्यत्परायणम् लौकिकाद्वचनान्मुख्यम् विष्णुनामानुकीर्तनम् विष्णुनाम सहस्राच्च शिवनामैकमुत्तमम् शिवनाम सहस्राच्च देव्या नामैकमुत्तमम् देवी नाम सहस्राणि कोटिसन्ति कुम्भज तेषु मुख्यम् दशविधम् नाम साहस्रमुच्यते गङ्गा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश गङ्गा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश गङ्गा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश रहस्य नाम साहस्रम् मुख्यम् दशसुतेष्वती तस्मात् सङ्कीर्तये नित्यम् कलिदोषनिवृत्तये मुख्यम् श्रीमातृनामेति न जानन्ति विमोहिताः विष्णुनाम परा केचित् शिवनाम परा परे न कश्चिदपि लोकेषु ललिता नाम तत्परः येनान्यदेवता नाम कीर्तितम् जन्म कोटिषु तस्यैव भवति श्रद्धा श्रीदेवी नाम कीर्तने चरमे जन्मनि यथा श्रीविद्योपासको भवेत् नाम साहस्रपाठश्च तथा चरम जन्मनि यथैव विरला लोके श्रीविद्याचार वेदिनः तथैव विरला लोके नाम साहस्रपाठकाः मन्त्रराज जपश्चैव चक्रराजाचनम् तथा रहस्य नाम पाठश्च नार्पस्य तपसः फलम् अपठन्नाम साहस्रम् प्रीणयेद्यो महेश्वरीम् स चक्षुषा विना रूपम् पश्येदेव विमूढधीः रहस्य नाम साहस्रम् त्यक्त्वा य सिद्धिकामुकः सभोजनम् विना नूनम् शृण्यवृत्तिमभीप्सति यो भक्तो ललिता देव्या स नित्यम् कीर्तयेदिदम् नान्यथा प्रेयते देवी कल्पकोटिशतैरपि तस्माद्रहस्य नामानि श्रीमातुः प्रयतः पठेत् इति ते कथितम् स्तोत्रम् रहस्यम् कुम्भसम्भव नाविद्या वेदिने ब्रूयात् ना भक्ताय कदाचन यथैव गोप्या श्रीविद्या तथा गोप्यमिदम् मुने पशुतुल्येषु न ब्रूयात्
जनेषु स्तोत्रमुत्तमम् यो ददाति विमूढात्मा श्रीविद्यारहिताय च तस्मै कुप्यन्ति योगिन्यो सोऽनर्घम् सुमहान् स्मृतः रहस्य नाम साहस्रम् तस्मात् सङ्गोपयेदिदम् स्वातन्त्र्येण मया नोक्तम् तवापि कलशोद्भव ललिता प्रेरणेनैव मयोक्तम् स्तोत्रमुत्तमम् कीर्तनीयमिदम् भक्त्या कुम्भयोने निरन्तरम् तेन तुष्टा महादेवी तवाभीष्टम् प्रदास्यति इत्युक्त्वा श्रीहयग्रीवः ज्ञात्वा श्रीललिताम्बिकाम् आनन्दमग्नहृदयः सद्यः पुलकितोऽभवत् इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्यसंवादे श्रीललितारहस्यनामसाहस्रफलनिरूपणम् नाम तृतीयोऽध्यायः समाप्तः।